सप्तमः सर्गः रामसमाश्वासनम्। एवमुक्तस्तु सुग्रीवो रामेणार्तेन वानरः अब्रवीत् प्राञ्जलिर्वाक्यं सबाष्पं बाष्पगद्गदः न जाने निलयन्तस्य सर्वथा पापरक्षसः सामर्थ्यं विक्रमं वापि दौष्कुले यस्य वाकुलं सत्यन्ते प्रतिजानामि त्यज शोकमरिन्दम करिष्यामि तथा यत्नं यथा प्राप्स्यसि मैथिलीं रावणं सगणं हत्वा परितोष्यात्मपौरुषं तथास्मि कर्ता न चिराद्यथा प्रीतो भविष्यसि अलं वैक्लव्यमालभ्य धैर्यमात्मगतं स्मर त्वद्विधानाम सदृशमीदृशं विद्धि राघवं मयापि व्यसनं प्राप्तं भार्याहरणजं महत् न चाहमेवं शोचामि न च धैर्यं परित्यजे नाहन्तामनुशोचामि प्राकृतो वानरोऽपि सन् महात्मा च विनीतश्च किं पुनर्धृतिमान् भवान् बाष्पमापतितं धैर्यान्निगृहीतं त्वमर्हसि मर्यादां सत्त्वयुक्तानां धृतिं नोत्स्रष्टुमर्हसि व्यसने वार्थकृच्छ्रे वा भये वा जीवितान्तके विमृशन् वै स्वया बुद्ध्या धृतिमान्नावसीदति बालिशस्तु नरो नित्यं वैक्लव्यं योऽनुवर्तते स मज्जत्यवशशोके भाराक्रान्ते वनौर्जले येषोऽञ्जलिर्मया बद्धः प्रणयात् त्वां प्रसादये पौरुषं श्रेयशोकस्य नान्तरं दातुमर्हसि ये शोकमनुवर्तन्ते न तेषां विद्यते सुखं तेजश्च क्षीयते तेषा न त्वं शोचितुमर्हसि शोकेनाभिप्रपन्नस्य जीविते चापि संशयः सशोकं त्यज राजेन्द्र धैर्यमाश्रय केवलग हितं वयस्य भावेन ब्रूमि नोपदिशामि ते वयस्य तां पूजयन्मेन त्वं शोचितुमर्हसि मधुरं सान्त्वितस्तेन सुग्रीवेण स राघवः मुखमश्रुपरिक्लिन्नं वस्त्रान्तेन प्रमार्जयन् प्रकृतिस्थस्तु काकुत्स्थः सुग्रीववचनात् प्रभुः सम्परिष्वज्य सुग्रीवमिदं वचनमब्रवीत् कर्तव्यं यद्वयस्येन स्निग्धेन च हितेन च अनुरूपं च युक्तं च कृतं सुग्रीवतत्त्वया येष च प्रकृतिस्थोऽहम् अनुनीतस्त्वया सखे दुर्लभो हीदृशो बन्धुः अस्मिन् काले विशेषतः किन्तु यत्नस्त्वया कार्यो मैथिल्याः परिमार्गणे राक्षसस्य च रौद्रस्य रावणस्य दुरात्मनः मया च यदनुष्ठेयं विस्तृब्धेन तदुच्यतां वर्षास्विव च सुक्षेत्रे सर्वं सम्पद्यते मयि मया च यदिदं वाक्यम् अभिमानात् समीरितं तत्त्वया हरिशार्दूल तत्त्वमित्युपधार्यताम् अनृतन्नोक्तपूर्वं मे न च वक्ष्ये कदाचन एतत्ते प्रतिजानामि सत्येनैव शपामि ते ततः प्रहृष्टः सुग्रीवो वानरैः सजवैः सह राघवस्य वचः श्रुत्वा प्रतिज्ञातं विशेषतः एवमेकान्तसम्पृक्तौ ततस्तौ नरवानरौ उभावन्योन्यसदृशं सुखं दुःखं प्रभाषताम् महानुभावस्य वचो निशम्य हरिर्नराणामशभस्य तस्य कृतं समेने हरिवीरमुख्यः तदा स्वकार्यं हृदयेन विद्वान् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे रामक्षमाश्वासनं नाम सप्तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।